अहोबिलं नारसिंहं गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहं हस्तौषीत्कमलापतिं गोविन्दकेशवजनार्दनवासुदेवा विश्वेश विश्वमधुसूदन विश्वरूपा श्रीपद्मनाभ पुरुषोत्तम पुष्कराट नारायणाच्युत नृसिंह नमो नमस्ते देवा समस्ता खलु योगी मुख्या गंधर्व विद्याधर किन्नराश्च यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यस्य प्रसादात् सततं लभन्ते तं नारसिंहं शरणं गतोऽस्मि ब्रह्मा शिवस्त्वं पुरुषोत्तमश्च नारायणोऽसौ मरुताम्पतिश्च चन्द्रार्कवायवग्निमरुद्गणाश्च त्वमेव तं त्वां सततं नतोऽस्मि स्वप्नेऽपि नित्यं जगतां त्रयाणां स्रष्टा च हन्ता विभुरप्रमेयः त्राता त्वमेकः त्रिविधो विभिन्नः तं त्वां नृसिंहं सततं नतोऽस्मि इति स्तुत्वा रघुश्रेष्ठः पूजयामास तं विभुं पुष्पवृष्टिः पपातासु तस्य देवस्य मूर्धनि साधु साध्वितं प्रोचुः देवा ऋषिगणैः सह देवावूचुः राघवेण कृतस्तोत्रं पञ्चामृतमनुत्तमं पठन्ति ये द्विजवराः तेषां स्वर्गस्तु शाश्वतः अहोबिलं नारसिंहं गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहं हस्तौषीत्कमलापतिं गोविन्दकेशवजनार्दनवासुदेवा विश्वेश विश्वमधुसूदन विश्वरूपा श्रीपद्मनाभ पुरुषोत्तम पुष्कराट नारायणाच्युत नृसिंह नमो नमस्ते देवा समस्ता खलु योगी मुख्या गंधर्व विद्याधर किन्नराश्च यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यस्य प्रसादात् सततं लभन्ते तं नारसिंहं शरणं गतोऽस्मि ब्रह्मा शिवस्त्वं पुरुषोत्तमश्च नारायणोऽसौ मरुताम्पतिश्च चन्द्रार्कवायवग्निमरुद्गणाश्च त्वमेव तं त्वां सततं नतोऽस्मि स्वप्नेऽपि नित्यं जगतां त्रयाणां स्रष्टा च हन्ता विभुरप्रमेयः त्राता त्वमेकः त्रिविधो विभिन्नः
तं त्वां नृसिंहं सततं नतोऽस्मि इति स्तुत्वा रघुश्रेष्ठः पूजयामास तं विभुं पुष्पवृष्टिः पपातासु तस्य देवस्य मूर्धनि साधु साध्वितं प्रोचुः देवा ऋषिगणैः सह देवावूचुः राघवेण कृतस्तोत्रं पञ्चामृतमनुत्तमं पठन्ति ये द्विजवराः तेषां स्वर्गस्तु शाश्वतः। अहो बिलं नारसिंहं गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहं हस्तौ शीत्कमलापतिं गोविन्दकेशवजनार्दनवासुदेवा विश्वेश विश्वमधुसूदन विश्वरूपा श्रीपद्मनाभ पुरुषोत्तम पुष्कराट्ट नारायणाच्युत नृसिंह नमो नमस्ते। देवा समस्ता खलु योगी मुख्याः गंधर्व विद्याधर किन्नराश्च यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यस्य प्रसादात् सततं लभन्ते तं नारसिंहं शरणं गतोऽस्मि। ब्रह्मा शिवस्त्वं पुरुषोत्तमश्च नारायणोऽसौ मरुताम्पतिश्च चन्द्रार्कवायवाग्निमरुद्गणाश्च त्वमेव तं त्वां सततं नतोऽस्मि। स्वप्नेऽपि नित्यं जगतां त्रयाणां स्रष्टा च हंता विभुरप्रमेयः त्राता त्वमेकः त्रिविधो विभिन्नः तं त्वां नृसिंहं सततं नतोऽस्मि इति स्तुत्वा रघुश्रेष्ठः पूजयामास तं विभुं पुष्पवृष्टिः पपातासु तस्य देवस्य मूर्धनि साधु साध्वितं प्रोचुः देवा ऋषिगणैः सह देवावूचुः राघवेण कृतस्तोत्रं पञ्चामृतमनुत्तमं पठन्ति ये द्विजवराः तेषां स्वर्गस्तु शाश्वतः। अहो बिलं नारसिंहं गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहं हस्तौ शीत्कमलापतिं गोविन्दकेशवजनार्दनवासुदेवा विश्वेश विश्वमधुसूदन विश्वरूपा श्रीपद्मनाभ पुरुषोत्तम पुष्कराट्ट नारायणाच्युत नृसिंह नमो नमस्ते। देवा समस्ता खलु योगी मुख्याः गंधर्व विद्याधर किन्नराश्च यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान्
विद्याबले कीर्तिमतीं च लक्ष्मीं यस्य प्रसादात् सततं लभन्ते तं नारसिंहं शरणं गतोऽस्मि। ब्रह्मा शिवस्त्वं पुरुषोत्तमश्च नारायणोऽसौ मरुताम्पतिश्च चन्द्रार्कवायवग्निमरुद्गणाश्च त्वमेव तं त्वां सततं नतोऽस्मि। स्वप्नेऽपि नित्यं जगतां त्रयाणां स्रष्टा च हन्ता विभुरप्रमेयः त्राता त्वमेकः त्रिविधो विभिन्नः तं त्वां नृसिंहं सततं नतोऽस्मि। इति स्तुत्वा रघुश्रेष्ठः पूजयामास तं विभुं पुष्पवृष्टिः पपातासु तस्य देवस्य मूर्धनि। साधु साध्वितं प्रोचुः देवा ऋषिगणैः सह देवावूचुः राघवेण कृतस्तोत्रं पञ्चामृतमनुत्तमं पठन्ति ये द्विजवराः तेषां स्वर्गस्तु शाश्वतः। अहो बिलं नारसिंहं गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहं हस्तौ शीत्कमलापतिं गोविन्दकेशवजनार्दनवासुदेवा विश्वेश विश्वमधुसूदन विश्वरूपा श्रीपद्मनाभपुरुषोत्तमपुष्कराट् नारायणच्युत नृसिंह नमो नमस्ते। देवा समस्ता खलु योगी मुख्याः गंधर्व विद्याधर किन्नराश्च यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यस्य प्रसादात् सततं लभन्ते तं नारसिंहं शरणं गतोऽस्मि। ब्रह्मा शिवस्त्वं पुरुषोत्तमश्च नारायणोऽसौ मरुताम्पतिश्च चन्द्रार्कवायवग्निमरुद्गणाश्च त्वमेव तं त्वां सततं नतोऽस्मि। स्वप्नेऽपि नित्यं जगतां त्रयाणां स्रष्टा च हन्ता विभुरप्रमेयः त्राता त्वमेकः त्रिविधो विभिन्नः तं त्वां नृसिंहं सततं नतोऽस्मि। इति स्तुत्वा रघुश्रेष्ठः पूजयामास तं विभुं पुष्पवृष्टिः पपातासु तस्य देवस्य मूर्धनि। साधु साध्वितं प्रोचुः देवा ऋषिगणैः सह देवावूचुः राघवेण कृतस्तोत्रं पञ्चामृतमनुत्तमं पठन्ति ये द्विजवराः तेषां स्वर्गस्तु शाश्वतः।